अस्तु। सर्वेभ्यो नमस्कारः। आगच्छन्तु अस्माकं सनातनधर्मस्य विषये प्रवचनं, तदनन्तरं चन्दमामा कथा पठन वर्गे सर्वेषां प्रति आह्वानं व्यवहरामि। आगच्छन्तु। यथा वयं कुर्मः तथैव प्रप्रथमं भारतमातुः प्रति वन्दे मातरं गायामः। तदनन्तरम् अस्माकं वेद गणेश इत्यादि प्रार्थनाश्लोकान् अपि पठामः। अस्तु, आगच्छन्तु। प्रप्रथमं वन्दे मातरम्। क्षम्यताम्। वन्दे मातरम्, वन्दे मातरम्, सुजला सुफला मलयज शीतला सस्यश्यामला मातरम्, वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी फुल्लकुसुमित द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरम्, वन्दे मातरम्, वन्दे मातरम्। धन्यवादः। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीद सादनम्। श्रीमहागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। ॐ श्रीमहासरस्वत्यै नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय
दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्ति शान्ति शान्तिः। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। धन्यवादः। सर्वेषां प्रति पुनरेकवारम् आह्वानं व्यवहरामि। अस्माकं मध्ये पुनः ब्रह्मश्री नरेन्द्र काप्रे वर्यस्य दर्शनम् अभवत्। अस्माकं अत्यन्त सौभाग्यमस्ति। ब्रह्मश्री नरेन्द्र काप्रे वर्यः संस्कृतभारती तेलंगाणा प्रान्तस्य गौरवाध्यक्षः एवं घनपाठी एवं शताधिक देवालयानां प्राणप्रतिष्ठा अपि महोदय कृतवन्तः। तदनन्तरम् अस्माकं चन्दमामा कथा पठनकार्यक्रमस्य आरम्भात् पूर्वं प्रप्रथमं तु अस्माकं मध्ये हर्षमहोदयः उपस्थितः अस्ति। हर्षमहोदयः संस्कृतभारती केनडा देशस्य आयोजकः अस्ति। अहं प्रप्रथमं तं स्वपरिचयम् एवं संस्कृतभारती केनडा देशस्य कार्यक्रमाणां विवरणानि एवं संस्कृतभारती केनडा अपि कथापठनकार्यक्रमं प्रचालयति। तस्य कार्यक्रमस्य विवरणमपि कृपया ददातु इति हर्षमहोदयम् अहं प्रार्थयामि। हर्षमहोदय आगच्छन्तु। नमो नमः। बहु धन्यवादः। मम सौभाग्यम् अत्र आगत्य एतादृशं कार्यक्रमार्थम् अहं द्रष्टुं शक्नोमि। सत्यं 10 वर्षेभ्यः पूर्वं संस्कृतभारती केनडा औपचारिकरूपेण संस्थारूपेण निरूपिता। संस्कृतभारती विषये तु अत्र सर्वे प्रायः जानन्ति एव। तस्मात् पूर्वमपि केनडादेशे संस्कृतभारतीजनाः कार्यं कृतवन्तः, परन्तु औपचारिकसंस्था नान् प्राफिट् रजिस्ट्रेशन् 10 वर्षेभ्यः पूर्वम् इत्युक्ते 2014 मध्ये सञ्जातं। तदा आरभ्य यथा अन्यत्र भवति संस्कृतपठनपाठनकार्यं तु प्रचलति एव। यथा आनन्द महोदय सूचितवान्, कोविड् कालसमये सर्वे आन्लैन् एव भूत्वा संस्कृतं पठनम् इष्टवन्तः। तदा आरभ्य इत्युक्ते विश्वसंस्कृतदिनं 2020 3 ऑगस्ट 2020 आरभ्य प्रतिदिनं प्रचलति कथामाला कार्यक्रमः। इदानीं तु प्रतिदिनस्य वारचतुष्टयं भिन्नभिन्नस्थानेषु कार्यकर्तारः आन्लैन् चालयन्ति। आस्ट्रेलिया संस्कृतभारतीजनाः, सिङ्गपूर् संस्कृतभारतीजनाः, UK संस्कृतभारतीजनाः, अपि च केनडा USA संस्कृतभारतीजनाः स्वस्थानस्य रात्रिसमये निद्रा समयात् पूर्वं
अर्धघण्टात्मकं कथापठनं सम्भाषणसन्देशतः बालमुदिनी कथा एकपुटात्मकं यत् भवति सा कथा प्रतिदिनं नूतना कथा पठनं प्रचलति। अधिकं विवरणं तु न वदामि इदानीं, परन्तु तस्य विषये एक लिङ्क् अत्र स्थापयामि, जनाः इच्छन्ति चेत् स्वयं द्रष्टुं शक्नुवन्ति। katha.sbusA.org विस्मृतवान् ऑन HTTP स्थापनीयं तत्र। अपि च संस्कृतभारतीये केनडा विषये ज्ञातुम् इच्छन्ति चेदपि तत्र संस्कृतभारती.ca वेब्सैट् एव अस्ति। अन्य कोऽपि प्रश्नः अस्ति चेत् अनन्तरमपि प्रष्टुं शक्नुमः। अहं चिन्तयामि इदानीं अस्तु अस्तु महोदय, धन्यवादः। अस्तु, अनन्तरं यथा चिन्तितवन्तः प्रभाकरराव महोदय, प्रप्रथमं तु अहम् अस्माकं कापे गुरुमहोदयं महोदयं आशीर्वचनानि वक्तुम् आह्वयामि। आह्वयामि। नरेन्द्र काप्रेवर्यः कृपया अत्र आगत्य मार्गदर्शनवाक्यानि आशीर्वादवाक्यानि वदतु इति चरणस्पर्शं कृत्वा प्रार्थयामि। महोदय आगच्छन्तु। हरि ओम्। नमः सर्वेभ्यः। महोदय कृपया वीडियो वीडियो आन् कर्तुं सम्यक् श्रूयते महोदय, किन्तु प्रकटनं करोति चेत् अस्तु, धन्यवादः। वेदसंस्कृतिसमितेः नैरन्तर्येण प्रयत्नाः सन्ति, उपक्रमाः सन्ति, कार्यक्रमाः सन्ति, आयोजनानि सन्ति। एकम् एव लक्ष्यं संस्कृतस्य प्रसारः, संस्कृतेः रक्षणं, स्व उद्धारः। ऋषिकल्पः श्रीमान् प्रभाकर महोदयः इदं सर्वं बहुभ्यः वर्षेभ्यः चिन्तयन्, स्वयं पठन्, अन्यान् पाठयन्, बोधयन्, प्रचारयन् अस्ति। गृहस्थः सन् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् इति या उक्तिः सा साक्षात्कर्तव्या, अनुभूतव्या इत्यस्य उदाहरणमेव प्रभाकर महोदयस्य जीवनम्। अत्र वेदसंस्कृतिसमितेः पक्षतः प्रति शनिवासरे, प्रति भानुवासरे यानि मेलनानि भवन्ति, तेषु ये शतशः जनाः आगच्छन्ति, ते सर्वे प्रभाकर महोदयस्य प्रेरणया, प्रेम्णा, प्रबोधनेन, आनन्दस्य लाभाय च आगच्छन्ति इति सर्वेषाम् अनुभवाः सन्ति। गतमासात् आरभ्य नूतनः उपक्रमः आरब्धः, कथावाचनं, कथापठनं। चन्दमामा पुस्तकं स्वीकृत्य
ततः एकां कथां क्रमशः सर्वे पठन्ति। कथा माध्यमेन भाषायाः व्याकरणस्य सद्गुणानां जीवनस्य च ज्ञानं भवति। कथापठनम् अस्माभिः नूतनतया आरब्धम्। केनडा देशे अन्येषु देशेषु च अस्मद्बान्धवाः एव संस्कृतभारती कार्यकर्तारः एव बहुभ्यः वर्षेभ्यः बहुत्र नियतरूपेण कथा पठनं कुर्वन्तः सन्ति इति इदमिदानीमेव अस्माभिः ज्ञातं हर्षमहोदयस्य कथन श्रवणे। कीदृशोऽयं संयोगः पश्यतु। अद्य हर्षमहोदयस्य मार्गदर्शनम् अस्माकं कृते कार्यस्य संस्कृतस्य अभिवृद्धये अत्यन्तम् उपयोगाय अस्ति, उपयोगकरम् अस्ति। सुदिनमद्य हर्षवर्याय सर्वेभ्यः पक्षतः अहं वन्दनानि स्वागतं धन्यवादान् च समर्पयामि। अद्य ऋषीणां पूजनस्य ऋषीणां स्मरणस्य दिनम्। ऋषिपञ्चमी, भाद्रपद शुक्लपञ्चमी। अद्यतन दिवसस्य अनेके विशेषाः। सामगानाम् उपाकर्म अद्य क्रियते। ऋषिपञ्चमी ऋषिपूजन व्रतं प्रायः वृद्धाः स्त्रियः आचरन्ति। 5 वर्षात्मकं वा 7 वर्षात्मकं वा एवं तस्य प्राचीन व्रत ग्रन्थेषु विवरणमपि भवति। विश्वामित्र जमदग्नि भरद्वाज गौतम अत्रि वसिष्ठ कश्यपाः प्रधानतया एते सप्तर्षयः। वयं सर्वे कस्यचन ऋषेः वंशपरम्परायां विद्यापरम्परायां च उत्पन्नाः। अस्माकं प्रत्येकस्य एकं गोत्रं भवति। गोत्रं नाम तस्य अपत्यं, नाम तस्य वंशे वयं जाताः। केचन वसिष्ठाः भवन्ति, केचन भारद्वाजाः भवन्ति, केचन गौतमाः भवन्ति, केचन आत्रेयाः भवन्ति, केचन काश्यपाः भवन्ति, केचन जमदग्नयः भवन्ति। तेषां ऋषीणां स्मरणं पूजनं तर्पणं सर्वेषां कृते परमम् आवश्यकम्। ऋषयः के इत्युक्तौ साक्षात्कृतधर्माणः ऋषयो बभूवुः इति
शास्त्रेषु वदन्ति यैः येन धर्मः साक्षात्कृतः। धर्मः साक्षात्कृतः इत्यस्य अर्थः धर्मस्य ज्ञानं, धर्मस्य अनुष्ठानं, ज्ञातस्य धर्मस्य अनुष्ठानं, अनुष्ठितस्य धर्मस्य फलदर्शनं, फलभोगः, रसास्वादः। ज्ञानतः आरभ्य फलपर्यन्तं कश्चन उपक्रमः। तत् आध्यात्मिकजीवने, उन्नतजीवने अस्मत्पूर्वजाः ऋषयः अनुभूय बोधितवन्तः। इदानीं लोके विशिष्य शिक्षणक्षेत्रे पुस्तकेषु पूर्वं पाषाणयुगमासीत्, ते जनाः अज्ञानिनः आसन्, तेषां भोजनमपि नासीत्, तेषां किमपि ज्ञानं नासीत् इति यद् वदन्ति, वस्तुतः तत् सर्वमपि असत्यं, मिथ्या। तद् भाषणम् अत्यन्तं कुबुद्ध्या, दुष्ट किं वदामः, संकल्पेन भवति। वस्तुतः स्थितिः अन्या एव। अस्मत्पूर्वजाः ये ऋषयः, तेषां विज्ञानं, तेषां जीवनं, तेषाम् आरोग्यं, तेषां बलं, तेषां स्वभावः, तेषां गुणाः, तेषां सौन्दर्यं, तेषां सामर्थ्यं, तेषां समृद्धिः, एतत् सर्वमपि अस्मदपेक्षया बहु प्रगतं, प्रगल्भम्, उन्नतम् आसीत् इति संस्कृतज्ञानेन अवश्यं भवति। यं कमपि शास्त्रग्रन्थं वा, पुराणग्रन्थं वा, स्मृतिग्रन्थं वा पश्यामः, सर्वे चकिताः भवन्ति, मुग्धाः भवन्ति। अहो पाण्डित्यम्, अहो विज्ञानं, कीदृशी सत्यनिष्ठा, कीदृशः श्रमः, कीदृशं तपः तेषां ऋषीणां। यदि पदार्थविज्ञाने एव पश्यामः, गौतमस्य सूत्रेषु पश्यन्तु, इदानीं गुरुत्वमिति, द्रवत्वमिति यान् विषयान् इदमिदानीं जनाः किञ्चित् किञ्चित् ज्ञातुं प्रवर्तन्ते, ते सर्वे अंशाः महर्षिणा गौतमेन पूर्वमेव उद्घोषिताः। केवलं तावदेव न, कालः, दिशः, आकाशः, मनः, आत्मा, एतेषाम् अतीन्द्रियगोचराणां पदार्थानाम् इदमित्थतया निरूपणं महर्षि गौतमः अस्मान् बोधयति। भृगोः कार्यं पश्यतु, महर्षेः भृगोः कार्यं पश्यतु। कीदृशं गृह नगर रथादि वास्तुनिर्माणं सः बोधयति, कथं ग्रहाणां भूतले जीवानां सम्बन्धः कीदृशः,
एवम् अतिसूक्ष्मान् अंशान् कथं ते बोधितवन्तः? विश्वामित्रस्य पश्यतु, धनुर्वेदविषये, मन्त्ररहस्यविषये कीदृशं विज्ञानं। वसिष्ठस्य पश्यतु, कीदृशम् आध्यात्मिकं विज्ञानम्। अस्तु, तात्पर्यम् एतावदेव। अस्माकं स्वाभिमानः, अहं भारतीयः, मम महत् सौभाग्यं भारते मम जन्म। अहं पुण्यपुरुषः, यद् परमात्मा अनुग्रहं कृत्वा भारते मां प्रेषितवान् ऋषीणां कुले। तादृशं विज्ञानं, तादृशं जीवनं, संस्काराः, संस्कृतिः, भाषा एवं अतिविलक्षणं बहुमूल्यं साधनम् अनायासेन वयं प्राप्तवन्तः। तदर्थम् अस्माकम् अहोभाग्यम्। अनायासेन यद् अस्माभिः प्राप्तं तस्य मूल्यम् अवश्यं चिन्तनीयम्। तत्र विश्वासः, तस्य अभिमानः अवश्यं कर्तव्यः। तेन स्वस्य जीवनस्य परिष्कारः, जीवनस्य उत्कर्षः साधनीयः, अन्ये बोधनीयाः। अस्माकं कृते पाश्चात्यानाम्, अवैदिकानाम्, असंस्कृतानां वाक्यश्रवणस्य आवश्यकता नास्ति, तेषाम् अनुगमनस्य आवश्यकता नास्ति। अस्माकम् अनुगमनं ते कुर्युः, अस्माकं चरित्रं ते शिक्षेयुः, अस्माकं विज्ञानं ते गृह्णीयुः। तादृशं विलक्षणं सर्वं ऋषयः अनुगृहीतवन्तः। तेषां ऋषीणां स्मरणस्य, पूजनस्य अद्य दिनम् इति कृत्वा सर्वेभ्यः ऋषिभ्यः, यथा वेदमन्त्रे अस्ति, इदन्नम ऋषिभ्यः पूर्वजेभ्यः पूर्वेभ्यः पथिकृद्भ्यः, पूर्वेभ्यः पथिकृद्भ्यः ऋषिभ्यः इदं नमः। नमस्कृत्वा सर्वेभ्यः धन्यवादान् प्रणामान् समर्प्य जयतु भारतं, जयतु संस्कृतम्। संस्कृत भारतं, समृद्ध भारतं, समर्थ भारतम्। आगच्छन्तु। वेद संस्कृति समिति पक्षतः अधिक संख्यया भागं स्वीकृत्य एतान् कार्यक्रमान् वयम् अस्माकं लाभाय स्वीकुर्मः, तत्र प्रविशामः, समितेः लक्ष्यं साधयामः। धन्यवादः। नमस्कारः महोदय। धन्यवादः महोदय। अस्तु, अस्माकं हर्षमहोदय किञ्चित् अग्रे किमपि कार्यमस्ति इति महोदय उक्तवान्। महोदय, भवान् गन्तुम् इच्छति चेत् यदा भवान् स्थातुं शक्यते अत्र भवतु। अस्तु, किन्तु भवान् अत्र आगतवान्। धन्यवादः महोदय। प्रभाकर राव महोदय। अग्रे चन्द्रमामा शेर् कुर्मः। चन्द्रमामा पठामः। आम्, अस्तु अस्तु, अहं शेर् करोमि कथाम्। अहं
द्वितीये पुटे काय आं महोदय। अत्र पुनः एकवारं पुनस्मरणम् इति वयं कुर्मः। कथायाः पुनस्मरणम् इति प्रप्रथमम् एकवारं कुर्मः। वयं सप्ताहद्वयात् पूर्वम् आरम्भं कृतवन्तः परोपकारी इति कथायाः पठनं वयं आरम्भं कृतवन्तः। कथायाः विषयम् एवमस्ति। नारायणकूटम् इति ग्रामः, तत्र रमणः इति परोपकारी। अत्र नारायणकूटस्य ग्रामस्य किञ्चित् कष्टं अभवत्। तत्र रमणमहोदयः ग्रामस्य जनानां प्रति उपकारं कृतवान्। ग्रामे अत्र धनिकः अस्ति, धनगुप्तः इति धनिकः अस्ति, किन्तु सः तु किमपि सहायं न करोति। रमणः तु ये जनाः सहायं कुर्वन्तः सन्ति तेषां प्रति अत्र प्रचारं करोति। धनगुप्तः किञ्चित् क्रोधं प्राप्नोति, यतः सः किमपि सहायं न कृतवान् इति। तदनन्तरं सः उक्तवान्, सः तु क्रोधं प्रकटयति रमणमहोदयस्य प्रति। अस्तु, तदनन्तरं रमणमहोदय अपि क्रोधं प्राप्नोति। किन्तु अत्र रमणमहोदयस्य पिता एवं ग्रामस्य ज्येष्ठजनाः अपि वदन्ति, अत्र धनगुप्तः तु दुष्टः, तस्य प्रति क्रोधं मा करोतु, कलहं मा करोतु इति। किन्तु रमणः तु चिन्तयति, न, प्रतीकारं करणीयम् इति रमणः चिन्तयति। तस्मिन् समये ग्रामे एकः मल्ल प्रवीणः तत्र प्रवेशं करोति। रमणः चिन्तयति, अस्मिन् समयमेव उत्तमसमयमस्ति, मल्लम् अत्र धनगुप्तस्य प्रति अहं प्रेषयामि। तत्र कलहः भवति, मल्लः धनगुप्तं मारयति इति किमपि चिन्तयित्वा तत्र प्रेषयति। यावत्पर्यन्तं वयं कथायाः पठनं कृतवन्तः। अस्तु, आगच्छन्तु इदानीं कथापठनस्य अनुवर्तनं कुर्मः। अस्तु, तत्र वयं स्मः। केचित् ग्रामवृद्धाः तदपि अभवत्। तदनन्तरम् अत्र अस्तु, धनगुप्तस्य कृते प्रतीकारं कर्तुं एषः एव समुचितः समयः इति रमणः चिन्तितवान्। मल्लं प्रति उक्तवान् च, एतस्मिन् ग्रामे धनगुप्तः नाम महान् धनिकः अस्ति, सः मल्लविद्यां बहु आद्रियते, आदरं करोति इति। तस्य समीपं गत्वा प्रार्थनां करोतु, सः अवश्यं साहाय्यं करिष्यति एव इति रमणः मल्लं प्रति वदति, प्रेरयति। अस्तु, गच्छन्तु, तत्र गत्वा पृच्छन्तु इति। अस्तु, मल्लः धनगुप्तस्य गृहं गत्वा धनगुप्तं प्रार्थितवान्। किं प्रार्थितवान्? गुप्तमहाशय, अहं मल्लः, मल्लविद्यायां भवतः अतीव आदरः इति श्रुतवान्। मम मल्लविद्या प्रदर्शनार्थं कृपया व्यवस्थां करोतु। पारितोषिकरूपेण 100 दीनारां यदि दीयन्ते अहं बहु सन्तुष्टः भवामि इति सः मल्लः धनगुप्तं प्रति वदति। अत्र एतदस्ति,
रमणः तु प्रेरयितुम् इच्छन्ति, किन्तु मल्लः तु किञ्चित् धनं प्राप्तुम् इच्छन्ति। अतः मल्लः धनगुप्तस्य समीपे गत्वा प्रार्थयति, महोदय अहं तु मल्लयुद्धप्रवीणः, कृपया व्यवस्थां करोतु, किञ्चित् योजनां करोतु, जनानाम् आह्वयतु, अत्र अहं मल्लयुद्धप्रावीण्यम् अहं दर्शयामि, मम प्रति तु भवान् 100 दीनारं, केवलं 100 दीनाराम् एव ददातु इति सः उक्तवान्। 100 दीनारां यदि दीयन्ते अहं बहु सन्तुष्टः भवामि इति सः वदति। अस्तु, तदनन्तरम् अस्माकं कथायाः पठनं आगच्छन्तु, एकमेकं कृत्वा तत्र आगच्छन्तु, कथापठनस्य अनुवर्तनं कुर्मः, अग्रे नयामः। अस्तु, प्रारम्भं कः कर्तुम् इच्छन्ति? कृपया हस्तम् उन्नयतु। अस्तु, अत्र उमासुन्दरी महोदये पठितुम् इच्छति चेत् कृपया वीडियो आन् कुर्वन्तु, कृत्वा आगच्छन्तु, कथां पठन्तु। अस्तु, आगच्छन्तु महोदये। नमस्कारं महोदय। नमस्कारः। मल्लस्य वचनं श्रुत्वा क्रुद्धः धनगुप्तः मल्लं तिरस्कृतवान्, उक्तवान्, भोः, स्वशरीरं केवलं स्थूलीकुर्वन् चत्वरवृषभः इव अटति। किं लज्जा न भवति? भवादृशान् दृष्ट्वा मम मनः जुगुप्सितं भवति। परस्पर क्रुद्धनं विना मल्लविद्यायां किम् अस्ति? यथा आगतः तथा एव प्रतिगच्छतु इति। उत्तमम्, उत्तमं महोदय। किञ्चित् धन्यवादः महोदय। अर्धमपि वक्तुम् इच्छति वा? यावत् भवता अवगतं तावदेव वक्तुम् इच्छति चेत् समीचीनं भवति। मल्लः धनगुप्तस्य समीपं गत्वा अकथयत्, सः 100 दीनारं स्वीकर्तुम् इष्टवान्, मल्लयुद्धं कृत्वा धनगुप्तेन सह। तदा धनगुप्तः वदति, त्वं केवलं बहु स्थूलशरीरान्, स्वशरीरं केवलं स्थूलीकुर्वन् चतुर्वृषभः इव अटति। अत्र चत्वरवृषभः इत्युक्ते మనకి అడవిలో చూసారా ఒక జంతువు తిరుగుతూ ఉంటుంది ఏమీ లేకుండా, దాన్ని చత్వర వృషభ అంటారు. వృషభ అంటే ఎద్దు, చత్వర వృషభ అంటే అడవిలో ఏమీ లేకుండా అలా తిరుగుతూ ఉంటుంది. అట్లాంటి ఎద్దులాగా తిరుగుతున్నావు నువ్వు అని చెప్పి ఉద్దేశం అన్నమాట. యత్ వృషభ వనే అవహేళన కరోతి, అవహేళనం కరోతి వృషభः आम्बोतु इति उक्त्वा आम्बोतु इति अर्थः। సత్యం సత్యం, ఆంబోతు అచ్చుబోసిన ఆంబోతు అంటారు కదా. సత్యం సత్యం. అచ్చోసిన ఆంబోతు అంటే ఊర్లలో కూడా తిరుగుతూ ఉంటాయి కదా మహోదయ. ఇప్పుడు వాటిని చూస్తే భయం అవుతుంది కదా. అత్ర అర్థమేవ అగ్రే గచ్చन्तु. ఓకే మహోదయ. चत्वर्वृषभः इव अटति। किं लज्जां न भवति? भवादृशान् दृष्ट्वा मम मनः जुगुप्सितं भवति। त्वं चत्ववृषभः इव अटति, त्वं निन्नु चूसि त्वं दृष्ट्वा अहं जुगुप्सितः भवति। अस्तु, तदनन्तरं वदति
भवान् यथा आगतः तथा एव प्रतिगच्छतु। प्रतिगच्छतु। यथा आगतः तथा एव प्रतिगच्छतु भवान् इति तिरस्कारं करोति। तिरस्कारम् अवमानम् एव करोति। अस्तु। तदनन्तरं अत्र डॉक्टर शारदा महोदये कृपया वीडियो ऑन करोतु। धन्यवादः महोदय। धन्यवादः। वीडियो प्राब्लम्। अस्तु, चिन्ता नास्ति, पठन्तु महोदय। धनगुप्तेन अपमानितः मल्लः क्रोधेन दन्तान् निष्पीडयन् रमणस्य गृहम् आगत्य उक्तवान्, भोः किमर्थम् असत्यं वदति? धनगुप्तः मल्लविद्यां तिरस्करोति। सः मम अपमानं कृतवान्। भवतः कारणात् इद प्रथमतया अहम् अपमानम् अनुभूतवान्। धनगुप्तः मल्लम् अपमानितं कृतवान्। सः मल्लः अतीव क्रोधितः अभवत्। सः रमणस्य गृहं गत्वा वदति, त्वया कारणतः धनगुप्तः गृहं गतवान्, सः मम अपमानं कृतवान्। प्रथमतया अहम् अपमानितवान् अभवत्। आम्, अस्तु, उत्तमम्। अस्तु, अन्य कोऽपि अत्र? भवतः कारणात् अपि भवतः कारणात् अहम् अवमानं प्राप्तवान्, अवमानितवान् इति मल्लः क्रोधेन रमणं प्रति वदति। उक्तवान्। अस्तु, उक्तवान्। अस्तु, अनन्तरम् अत्र अन्नपूर्णा महोदय। प्रथमवारम् अहम् अपमानितवान्। आम्, अस्तु, अपमानं प्राप्तवान् इति। नमस्कारः महोदय। नमस्कारः महोदय। वीडियो अस्ति वा कृपया? नास्ति वा? आं महोदय। आम्, अस्तु, चिन्ता नास्ति, पठन्तु। महाशय, धनगुप्तः भवन्तं यदा तिरस्कृतवान् मर्सितवान् च तदा भवान् किं तूष्णीं स्थितवान्? अये मूढा, भवतः मल्लविद्या तस्मिन् किञ्चित् प्रदर्शनीया आसीत्। इदानीम् अपि कालः न अतिक्रान्तः इति रमणः सपरिहासम् उक्तवान्। अस्तु, तस्य भावं वक्तुं शक्नोति वा महोदय? अहं प्रयत्नं करोमि महोदय। चिन्ता नास्ति, प्रयत्नं करोतु। प्रथमतया अहं न पठितवान् चन्दमामा कथा। चिन्ता नास्ति, अत्र एव धनगुप्तः भवान् किं तूष्णीं स्थितवान्? मूढा, भवतः मल्लविद्या तस्मिन् किञ्चित् भवान् किञ्चित् प्रदर्शनीयं करोति चेत् अहमपि सन्तोषम् अनुभूतवान् इति धनगुप्तः चिन्तितवान् इति अहं मन्ये। अस्तु, अस्तु, चिन्ता नास्ति। अत्र महोदय एकनिमिषं क्षम्यताम्। तत्र मर्सितवान् नास्ति, तत्र भत्स्थितवान् भवति चेत् इति अहं मन्ये। इन् द प्रिंट में तथैव दृश्यते। अस्तु, चिन्ता नास्ति, अहं वदामि, चिन्ता मा करोतु। अस्तु, सम्यक् एव। अत्र भत्सितवान् इति एव। भत्सति इत्युक्ते किमपि वदति इति किञ्चित् अवगमनं भवति। अस्तु, किन्तु अत्र
अर्धं प्रप्रथमं तु अर्धं पश्यामः। अत्र रमणः किं वदति? किञ्चित् प्रदर्शनीया आसीत्। अत्र प्रदर्शनीया आसीत् इत्युक्ते मल्लयुद्धस्य प्रदर्शनं अत्र मारयति चेत् सम्यक् भवति इति अत्र अर्थः आगच्छति। मल्लयुद्ध मल्ल कौशलं प्रदर्शयतु। अत्र प्रदर्शनं किमस्ति? धनगुप्तः तिरस्कृतवान्, अतः मल्लयुद्धस्य प्रदर्शनं करणीयम् इति सः उक्तवान्। इत्युक्ते मारयतु इति, धनगुप्तं मारित्वा आगच्छन्तु। अतः एव सः वदति इदानीम् अपि कालः न अतिक्रान्तः। इदानीं भवान् मम समीपे आगतवान्, चिन्ता नास्ति, पुनः गच्छन्तु, पुनः धनगुप्तस्य समीपे गच्छन्तु, तं मारित्वा आगच्छन्तु। अत्र मल्लविद्यायाः प्रदर्शनं कृत्वा भवान् आगच्छन्तु इति पुनः रमणः प्रेरयति। अत्र परिहासं करोति, मल्लं प्रति परिहासं करोति। अरे गच्छन्तु, गत्वा किञ्चित् मल्लयुद्धस्य प्रदर्शनं करोतु इत्युक्ते मारयित्वा, धनगुप्तं मारयतु। अत्र रमणस्य मनसि किमस्ति? प्रतीकारभावमस्ति। सः तु किमपि न कर्तुं शक्नोति, अतः सः मल्लं तत्र प्रेषयित्वा तस्य स्वप्रतीकारभावं निवारयितुम् इच्छन्ति। अतः एव सः वदति मल्लविद्यां तस्मिन् किञ्चित् प्रदर्शनीया आसीत् इति सः वदति। इदानीमपि कालः न अतिक्रान्तः, इदानीमपि कालमस्ति, गच्छन्तु एकवारं तत्र मारयित्वा आगच्छन्तु इति सः वदति। अस्तु, अनन्तरं कोऽपि अत्र किञ्चित् अधिकं विवरणं कर्तुम् इच्छन्ति चेत् कृपया आगच्छन्तु, नो चेत् अग्रे गच्छामः। अत्र उक्तं नाट् युक्तम्, उचितं कार्यं न उचितं, कार्यं न उचितं किल? आम्, अस्तु। अत्र अस्माकं सत्यनारायणमूर्तिमहोदय वा, नो चेत् कोऽपि अत्र अधिकं विवरणं? माधवी विवरणं दातु। अस्तु अस्तु, न, माधवी अस्ति पठनाय महोदय। अत्र वयं यावत् पठितवन्तः इदानीं पर्यन्तं, तेषां प्रति कोऽपि विवरणं दातुम् इच्छति चेत् कृपया आगच्छन्तु इति अहम् आह्वयामि। अत्र रमणः मल्लं प्रेरितवान्, अतः धनगुप्तं मारयतु किल? सत्यं सत्यं सत्यं, प्रेरितवान्। आम्, अत्र सत्यनारायणमूर्ति वा कोऽपि अत्र आगतवान्? आं महोदय, वदतु। आम्, किञ्चित् इदानीं पर्यन्तं वयं यत् पठितवन्तः तेषां किञ्चित् विवरणं दातुं शक्यते चेत्? अस्तु, चिन्ता नास्ति। माधवी महोदये, कृपया वीडियो आन् कुर्वन्तु। माधवी महोदय अस्ति वा? हरि ओम्। हरि ओम्, माधवी महोदय। महोदय, वीडियो आन् कर्तुं शक्नोति वा महोदय? वीडियो सम्यक्, चिन्ता नास्ति, स्थापयितुं शक्नोति चेत् स्थापयन्तु। पठतु महोदये, माधवी महोदये, आगच्छन्ति महोदय। वीडियो आन् कृत्वा सः
पठन्ति। अस्तु, माधवी महोदय किञ्चित् समयं स्वीकरोति चेत् स्वीकरोतु, अहम् अग्रे पठिष्यामि। अस्तु, पद्मजा महोदय कृपया वीडियो ऑन करोतु, पठनं करोतु। क्षम्यतां महोदय, वीडियो ऑन अस्तु, चिन्ता नास्ति, पठन्तु। अस्तु। अत्र महोदय तदेव महोदय, किञ्चित् कैन् यू प्लीज आम् सत्यं न दृश्यते वा? अत्र सत्यंतः सत्यं मल्लविद्याम् इदानीम् एव। महोदय न दृश्यते वा? अस्तु, चिन्ता नास्ति, अहं चिन्तयामि अत्र क्लेशः अस्ति इति। अहम् अग्रे पठामि। माधवी महोदय सिद्धा वा? चिन्ता मास्तु, वीडियो चिन्ता मास्तु महोदय, पठतु। पठामि वा महोदय? माधवी महोदयं पठतु। माधवी महोदयां क्षम्यतां महोदय, अहं पठितुं शक्नोमि। सत्यं मल्लविद्याम् इदानीमेव प्रदर्शयामि इति उक्त्वा मल्लः 5 प्रहारैः कुट्टितवान्। महोदय अग्रे गच्छन्तु, महोदय अग्रे गच्छन्तु, तदनन्तरं। अस्तु। प्रहारवेदनया रुदन् रमणः उक्तवान्, दुष्टः धनगुप्तः भवन्तम् अपमानितवान्, किन्तु भवान् मां प्रहृतवान्, किम् एतत् न्यायम्? अस्तु, विवरणं ददातु। सत्यं महोदय, अहं संस्कृते एव न वक्तुं शक्नोमि। प्रयत्नं करोतु, संस्कृते एव वक्तुम् आवश्यकं। प्रयत्नं करोतु महोदय। भवती वक्तुं शक्नोति महोदय, प्रयत्नं करोतु। भवती तु सत्यमेव इति सः उक्तवान्, मल्लः उक्तवान्। मल्लविद्यां तु प्रदर्शनीयमेव, परन्तु इदानीमेव प्रदर्शयामि, परन्तु धनगुप्तं न प्रहारं करोमि, भवन्तमेव प्रदर्शयामि इदानीम् इति रमणः उक्तवान्। उक्त्वा रमणं प्रति मल्लः उक्तवान्। उक्त्वा मल्लः 5 प्रहारैः कुट्टितवान् रमणं। कुटितवान् अर्थात् किम्? पौण्डिङ्ग्। ताडितवान्। अस्तु, धन्यवादः महोदय। ताडितवान्, प्रहारवेदनया रुदन् रमणः उक्तवान्। रमणः तत् प्रहारेण वेदना अनुभूतवान्। तथा सः उक्तवान्, अनुभूय उक्तवान्, दुष्टः धनगुप्तः भवन्तम् अपमानितवान्। अपमानं तु धनगुप्तः कृतवान्, परन्तु भवान् मां प्रहृतवान्। इदानीं किम् एतत् न्यायम् इति मल्लं पृष्टवान् रमणः। मल्लः पृष्टवान्। रमणः मल्लं पृष्टवान्। सम्यक् वदति पद्मजा भगिनी, भवती किमर्थं तथैव चिन्तयति? अहं न वक्तुं शक्नोमि इति कथं चिन्तयति? सम्यक् उक्तवती खलु? किञ्चिदेव जानामि महोदय, संस्कृतं प्रवेशः एव कृतवती। इन्फीरियारिटी काम्प्लेक्स् मा भवतु, अधिकं चिन्तयतु, अहं कर्तुं शक्नोमि इति चिन्तयतु। अस्तु महोदय, धन्यवादः। महोदय, अत्र
सर्वेषां प्रति अहं तु एकमेव वदामि, अस्माकं नरेन्द्र काप्रे वर्यः अपि वदन्ति एवमेव, वयं सर्वे विद्यार्थिनः, अत्र कोऽपि अधिकं जानाति कोऽपि स्वल्पं जानाति इति नास्ति, सर्वे संस्कृत अध्ययनं, संस्कृते सम्भाषणं, संस्कृतभाषायाः किञ्चित् कौशलं प्राप्तुं प्रयत्नरताः एव वयं सर्वे, एवमेव अग्रे गच्छामः। अतः एव अत्र अस्मिन् चन्दमामा कथायाः पठनं करोतु इति अस्माकं नरेन्द्र काप्रे वर्यः मार्गदर्शनं कृतवान्। अतः एव वयं चन्दमामा कथायाः पठनमपि कृतवन्तः सन्ति। अस्तु, अतः मा चिन्तयन्तु, किमपि यावत् शक्यं तावत् विवरणं दातव्यम् इति मम चिन्तनम्। अस्तु, धन्यवादः। अनन्तरं माधवी महोदये। एकः संशयः, सैम्पल् शब्दस्य संस्कृतशब्दं किम्? महोदये, सैम्पल् शब्दस्य संस्कृतशब्दं किं शब्दस्य? सैम्पल्, इंग्लिश् सैम्पल् आङ्ग्लपदस्य वा? अस्तु, आङ्ग्लपदस्य तु अहं न जानामि, झटति मम मनसि तु न आगच्छति। अस्तु महोदय, चिन्ता नास्ति। नमूना महोदय, नमूना नमूना इस् वर्ड नो संस्कृत, नमूनं रूपेण। ओके, मल्लः नमूना रूपेण प्रहारं कृतवान् रमणः। मल्ल विद्या प्रदर्शितवान्, किञ्चित् नमूना प्रदर्शितवान्। अस्तु अस्तु, सम्यक्, धन्यवादः। माधवी महोदये सिद्धा वा? माधवी महोदये सिद्धा वा? पठतु पठतु महोदय, माधवी महोदय, वीडियो चिन्ता मास्तु, पठतु। अस्तु, अत्र सत्यनारायणमूर्ति महोदय। माधवी महोदय महोदय वदतु। पठामि वा? माधवी महोदय आगच्छति महोदय। माधवी भवतः धनगुप्तस्य च महोदय, सत्यनारायण महोदय, एकनिमिषम्, माधवी महोदय अवकाशं ददामः। माधवी महोदये अत्र अन्म्यूट् कृत्वा पठतु। कृपया अन्म्यूट् करोतु महोदय। अन्म्यूट् करोतु महोदय। महोदय अन्म्यूट् करोतु। माधवी महोदये कृपया अन्म्यूट् करोतु। इदानीं पठतु। आं पठतु महोदय। कृपया म्यूट् मध्ये गतवती महोदय। इदानीमपि म्यूट् एव महोदय। म्यूट् చేస్తే మీరు వీడియో మ్యూట్ మధ్యలో మీరు ఇదవుతున్నారు, పర్వాలేదు, వీడియో అక్కర్లేదు, చదవండి. అస్తు, ధన్యవాదాలు. మళ్ళా మీరు మ్యూట్లోకి వెళ్ళిపోయారు తల్లి. వీడియో అక్కర్లేదమ్మా, మీరు చదవండి. మీరు మ్యూట్లోకి వెళ్తున్నారు, అన్మ్యూట్ చేస్తున్నారు, మళ్ళా మ్యూట్లోకి వెళ్తున్నారు, మళ్ళా అన్మ్యూట్ చేస్తున్నారు తల్లి. అస్తు, श्रूयते श्रूयते। మళ్ళా మ్యూట్లోకి వెళ్ళిపోయారు మహోదయ మీరు. మళ్ళా మ్యూట్లోకి వెళ్ళిపోయారు మీరు. अस्तु, सत्यनारायण महोदय कृपया आगच्छन्तु। क्षम्यताम्। नमस्ते महोदय। वीडियो स्थापयितुं शक्नोति वा? प्रयत्नं करोमि, एकनिमिषम्। महोदय, पठतु महोदय। महोदय, भवतः धनगुप्तस्य च मध्ये विद्वेषः स्यात्, अतः एव धनगुप्तं कुट्टयितुं
भवान् मां प्रोत्साहयति। मम अपमानस्य भवान् एव कारणम्, अतः भवन्तम् एव कुट्टितवान् इति उक्त्वा मल्लः निर्गतवान्। अस्तु महोदय विवरणं ददातु। विवरणं किञ्चित् मल्लः किञ्चित् क्रुद्धः अभवत्। अहं भवतः कारणेन एव अहं तत्र गतवान्, धनगुप्तः माम् अपमानितं कृतवान्, भवान् एव एतत् सङ्घटनायाः कारणं भवान् एव। इदानीं भवान् पुनः गन्तुम् इति प्रोत्साहयति। मम मल्लविद्या प्रदर्शन इदानीमेव कर्तुम् इदानीमेव करोमि इति सः चिन्तित्वा रमणम् एव मारितवान्। अनन्तरं सः निर्गतवान्, सः गतवान्। अच्छा, परिच्छेदे किमस्ति? धनगुप्तस्य च महोदय, भवतः धनगुप्तस्य मध्ये विद्वेषः स्यात्, अर्थात् किम्? आम् आम् आम्, भवान् द्वयोः मध्ये विद्वेषः अस्ति, तदैव मामेव भवान् उपकरणं कृत्वा किञ्चित् खेलनं कृतवन्तः इति। उत्तमम्। अत्र मल्लः ज्ञातवान् अत्र द्वयोः मध्ये विद्वेषः स्यात् इति मल्लः ज्ञातवान्। अतः एव सः रमणं मारितवान्, कुट्टित्वा उक्तवान्। तदनन्तरं सः स्वग्रामं वा स्वनगरं वा गतवान्, निर्गतवान् इति अस्ति। अनन्तरम् अन्तिममस्ति एतत्। माधवी महोदय आगच्छन्तु, अन्म्यूट् कृत्वा पठन्तु महोदय। पठन्तु। श्रूयते वा महोदय? श्रूयते। महोदय म्यूट् मध्ये भवती गतवती महोदय। माधवी महोदय। रमणः प्रतीकारं कुर्वन् मल्लं प्रेरितवान्। आम् सत्यं। मल्लः ज्ञातवान्, आम् आम्, कारणात् रमणं कुट्टितवान्। सत्यं सत्यं सत्यं। माधवी महोदय, पुनः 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 आम् श्रूयते इदानीं। पुनः म्यूट् म्यूट् अन्म्यूट् म्यूट् अन्म्यूट् भवति महोदय, कारणं किम् अहं न जानामि। अस्तु, आम् पठन्तु। दूरवाणी मध्ये पठन्तु महोदय। किन्तु स्क्रीन् न दर्शयामि। किमपि मा नोदयतु, पठतु। पठितुं शक्नोति वा महोदय? इदानीं पठन्तु। न दृश्यते वा? प्रवृत्तं सर्वं दूरवाणी मध्ये अस्ति, स्क्रीन् न दर्शयामि। अत्र स्वैप् करोतु महोदय। नमो नमः महोदय। ఒక్క నిమిషం प्रयत्नं करोमि। कृष्णमूर्ति महोदय हस्तं दत्तवान्। सुरेश बाबू महोदय। आं महोदय। पठन्तु, चिन्ता पठन्तु महोदय। प्रवृत्तं सर्वं वृत्तान्तं रमणस्य पिता ज्ञातवान्। सः रमणं आहूय वत्सा, धनगुप्तः दुष्टः, धनगुप्तेन सह व्यवहारः मास्तु, परोपकारार्थं प्रवृत्ताः, मानापयानयोः तुल्याः भवन्ति, अतः कर्तव्य वृद्धाय कार्ये प्रवृत्तः भवतु इति
उपदिष्टवान्। उपदिष्टवान्। अस्तु, धन्यवादः। पुनः पठतु महोदय, किमपि केचन दोषं सन्ति? महोदय कर्तव्यवृद्धय प्रभाकरराव महोदय, किञ्चित् समयम्। अस्तु, कृष्णमूर्ति महोदय, भवान् पठितुं शक्नोति वा? कृष्णमूर्ति महोदय, आं पठन्तु महोदय, पठन्तु। प्रवृत्तं सर्वं वृत्तान्तं रमणस्य पिता ज्ञातवान्। सः रमणम् आहूय वत्स, धनगुप्तः दुष्टः, धनगुप्तेन सह व्यवहारः मास्तु। परोपकारार्थं प्रवृत्ताः मानापमानयोः तुल्याः भवन्ति। अतः कर्तव्यवृद्धाय कार्ये प्रवृत्तं भवतु इति उपदिष्टवान्। अस्तु अस्तु महोदय। कर्तव्यवृद्धय, दीर्घं नास्ति, कर्तव्यवृद्धय नास्ति, वृद्धय महोदय। कर्तव्यबुद्धय महोदय, कर्तव्यबुद्धय, बुद्धया कार्योः प्रवृत्ता भवतु इति उपदिष्टवान्। अत्र कर्तव्यबुद्धिया इति कार्ये प्रवृत्तः भवतु। अत्र प्रवृत्तं सर्वं वृत्तान्तं रमणस्य पिता ज्ञातवान्। अत्र सर्वं रमणस्य पिता तु पूर्वमेव उक्तवान् च, धनगुप्तः दुष्टः, तस्य प्रति क्रोधं मा करोतु इति उक्तवान् च। किन्तु रमणः तु अग्रे गत्वा मल्लस्य उपयोगं कृत्वा किञ्चित् प्रयत्नं कृतवान्, अपमानं प्राप्तवान्। अतः रमणस्य पिता एवं सर्वं वृत्तान्तं ज्ञात्वा तत्र आगत्य, वत्स, धनगुप्तः दुष्टः, अहम् उक्तवान् एव, धनगुप्तेन सह व्यवहारः मास्तु इति अपि अहम् उक्तवान्। परोपकारार्थं, भवान् तु परोपकारार्थं करोति, परोपकारार्थं ये जनाः कुर्वन्ति, परोपकारार्थं प्रवृत्तजनानां प्रति मानापमानयोः तुल्याः। मानं प्राप्नोति वा अपमानं प्राप्नोति वा, द्वयोः विषये अपि समानरूपेण चिन्तनीयम्। अतः परोपकारार्थं प्रवृत्ताः मानापमानयोः तुल्याः भवन्ति, तेषां प्रति मानापमानयोः समानं भवन्ति। अतः कर्तव्यबुद्धिया कार्ये प्रवृत्तः भवतु। अस्माकं कर्तव्यं किम् इति एव भवान् बुद्धिया चिन्तयन्तु, बुद्धिया स्थापयन्तु। अतः कर्तव्यबुद्धिया, कर्तव्यं किमस्ति? परोपकारम् अस्माकं कर्तव्यमस्ति। एवमेव बुद्धिया स्थापयित्वा, अतः कर्तव्यबुद्धिया कार्ये प्रवृत्तः भवतु। प्रवृत्तः, वृत्तिः इति वयं वदामः। प्रवृत्तः पुनः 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 करोतु इति प्रवृत्ति इति अर्थम् आगच्छति। कार्ये प्रवृत्तः भवतु इति उपदिष्टवान्, उपदेशं दत्तवान्। उपदिष्टवान् इत्युक्ते उपदेशं दत्तवान्। अस्तु, एवं पित्रा उपदिष्टः रमणः ततः परं मनसा अपि धनगुप्तं न स्मृतवान्। तदनन्तरम् अवमानं प्राप्तवान्, पित्रा जनकस्य उपदेशमपि प्राप्तवान्। तदनन्तरं रमणः बुद्धिं सम्प्राप्य तदनन्तरं स्वकार्यम् एव कृत्वा धनगुप्तम् एकवारम् अपि न स्मृतवान् इति अस्मिन् कथस्य अन्तिमं वाक्यम् अस्ति। अत्र नीति किम् इति वयं चिन्तयामः चेत्, परोपकारं ये जनाः कुर्वन्ति ते कर्तव्यपालनम् एव
कुर्युः न तु दुष्टजनानां प्रति कलहं वा क्रोधं वा मा कुर्यात् इति अत्र नीति आगच्छति। अस्तु, इदानीं कोऽपि शक्यते चेत् कृपया अग्रे आगत्य संक्षिप्तरूपेण सम्पूर्णकथायाः विवरणं ददाति चेत् सम्यक् भवति। कोऽपि आगच्छति चेत् आगच्छन्तु, नो चेत् अहम् अस्माकं गुरुमहोदयम् अस्ति चेत् कोऽपि वक्तुम् इच्छन्ति चेत् एकदा ग्रामम् अस्ति। अत्र रमणः नाम एकः परोपकारी अभवत्। स एकदा महत्या वृष्ट्या गृहाणि शिथिलानि भवन्ति। अतः रमणः अभवन्। रमणः गृहे गत्वा धनं सङ्गृहीतवान्, नूतन गृहाणि निर्मितवान्। ततः सर्वे निर्मायितवान्। अतः रमणः परोपकारी नामेन प्रशंसितवान् सर्वैः। धनगुप्तः एकः धनिकः अभवत्, सः दुष्टः। अतः अहं जनानां धनं दत्वा अहं सर्वैः उपकारं कृतवान्, परन्तु अहं न परोपकारी नाम गृहीतवान्। अतः रमणं अपमानितवान्। एकदा रमणः धनगुप्तस्य गृहं गत्वा सम्भाषणं कृतवान्। अतः धनगुप्तः रमणम् अतीव अपमानं कृतवान्। सः रमणः प्रतीकारं बुद्ध्या चिन्तितवान्, किन्तु वृद्धाः रमणस्य पिता तं उपदिष्टवान्, न द्वेषं करोतु, धनगुप्तः अधिकः दुष्टः, तच्चिन्तनं त्यजतु। किन्तु रमणः न श्रुतवान्। एकदा समयः समीपग्रामस्थ मल्लः आगतवान्। सः रमणं तं प्रतीकारं कुर्वन् मल्लं प्रेरितवान्। मल्लं कथवान्, त्वं धनगुप्तस्य गृहं गत्वा प्रार्थयतु, अहं मल्लविद्यां प्रदर्शयितुम् आगतवान्। अतः 100 रूप्यकं दीनारं दातुं प्रयत्नं करोतु। किन्तु धनगुप्तः न अङ्गीकृतवान्, किन्तु मल्लम् अपमानितवान्। मल्लः अपमानं गृहीत्वा रमणं गृहं गत्वा तस्य कारणेन अहं धनगुप्तस्य गृहं गतवान्, अपमानम् अनुभूतवान्। किं कारणं तत् इदं वदतु। उदित्वा रमणं तस्य कारणेन नास्ति, तव कारणेन अहं धनगुप्तस्य गृहं गत्वा अपमानम् अनुभूतवान् इति उदित्वा रमणं पञ्चवारं कुट्टितवान्। मल्लः चिन्तितवान्, रमणः च
धनगुप्तः च मध्ये द्वेषम् अभवत्। तत् कारणेन रमणः अहं मल्लय प्रेरितवान्, किन्तु मल्लः रमणः again I don't know what to say again. पुनः मल्लं प्रेरितवान्, त्वं धनगुप्तस्य गृहं गत्वा त्वं मारयतु। किन्तु रमणस्य पिता सर्वं ज्ञातवान्, रमणम् उपदिष्टवान्, त्वं इदानीं द्वेषः अभवत्, किन्तु तदा न करोतु। धनगुप्तः अधिकः दुष्टः, दुष्टस्य प्रतीकारं वा प्रतीकारं या अथवा मा चिन्तयतु। पित्रा भाषणं श्रुत्वा रमणः पिता उदितवान्, त्वं परोपकारी अस्तु, किन्तु परोपकारार्थसमये मानम् अपमानं समानः भवति, तं न प्रामुख्यता न चिन्तयित्वा कार्यं कुर्वन्तु इति उपदिष्टवान्। रमणः तत्पर्यात् धनगुप्तस्य स्मरणं कदापि न कृतवान्। उत्तमम् उत्तमं महोदय। अन्य कोऽपि? ततः पर्यात्। ओके सर, ततः पर्यात्। अस्तु। अन्य कोऽपि संक्षेपरूपेण, अर्थात् निमेषद्वयं वा निमेषत्रयं वा स्वीकृत्य कथाकथनं बहु संक्षेपरूपेण कोऽपि वक्तुम् इच्छन्ति वा? అస్తు ఒక్క 2 నిమిషాలు తెలుగులో మాట్లాడతాను. ఇక్కడ చాలా మంది 30 మందికి పైగా ఉన్నారు, కానీ కథ చదవడానికి 5గురు 6గురు వచ్చినట్టున్నారు అంతేను. అలా కాకుండా కొంచెం కష్టమైనా సరే కథ గ్రూప్లో ముందుగానే పెట్టడం జరుగుతోంది. కథ పెట్టిన తర్వాత ఒక్కసారి మీరు ప్రింట్అవుట్ తీసుకునో లేకపోతే మీ ల్యాప్టాప్లోనో లేకపోతే ఫోన్లోనో ఒక్కసారి మీరు చదివేసుకుంటే కనుక, ఒక్కసారి 2 సార్లు చదివి కొంచెం అర్థం కూడా తెలుసుకుని అప్పుడు ఇక్కడ మీరు చదవడానికి ప్రయత్నం చేస్తే మీకు చదివేయడానికి మీకు కలుగుతున్నటువంటి భయం కలగకుండా ఉంటుంది. దయ ఉంచి ఈ ప్రయత్నాన్ని చక్కగా తీసుకుని అందరూ దీనిలో లాభం పొంది, మన గురువుగారు కాప్రే గారు చెప్పినట్టుగా ఈ కథా పఠనం అన్న దాని వల్లే మన తాలూకా సంస్కృత సంభాషణ కౌశలం కానీ, లేకపోతే దేవనాగరి లిపిలో పఠన కౌశలం కానీ, అట్లాగే కొత్త కొత్త పదాలు తెలుసుకునే అవకాశం కానీ, అట్లాగే కొత్త కొత్త పదాల యొక్క ప్రయోగం ఎట్లా చేస్తారు అన్నది తెలుసుకునే అవకాశం కానీ మనకి లభిస్తుంది. కాబట్టి మీరు ఇక్కడ నేను తక్కువ నేను ఎక్కువ నాకు సంస్కృతం రాదు అన్నటువంటి సిగ్గుపడాల్సిన అవసరం లేదు. మీరు చక్కగా ముందుకు రండి. ఎప్పుడు నేను శారద గారో లేకపోతే మరొకరో లేకపోతే మన ఆకేళ్ల వారో లేకపోతే శ్రీనివాసాచారి గారో మేమే కాకుండా మీరు కూడా ముందుకొచ్చి ఉత్సాహం చూపించి చదివినట్లయితే మన అందరికీ లాభం అవుతుంది. అందరం కలిసి నేర్చుకుందాం. ఇందులో ఎవరూ పండితులు కాదు, అందరం కొంచెం కొంచెం వచ్చిన వాళ్ళమేను. కాబట్టి అందరం కలిసి నేర్చుకుని మన సంస్కృత ప్రయాణాన్ని ఇంకా ఇంకా ముందుకు తీసుకెళ్ళి మన సంస్కృత ప్రేమని, సంస్కృతం మీద భాషాభిమానాన్ని ప్రకటన చేస్తూ మనం ముందుకు వెళ్ళే ప్రయత్నం చేద్దాం. అస్తు, ధన్యవాదः. తర్వాత మళ్ళీ వారం తర్వాత కథ ఏం చదువుదాము అన్నది మన ఆకెళ్ళ ప్రభాకర్ రావు గారు చెప్తారు. మహోదయ. పశ్యామः
न चिन्तितवान्। इदानीम् अग्रे अग्रे पश्यामः वा? प्रेषयतु, स्थापयतु, तत्र पुस्तकं स्थापयतु कृपया। तदनन्तरं किमस्ति, तदनन्तरकथा किमस्ति? बृहत्कथा मा स्वीकरोतु। बृहत्कथा तु अत्र बृहत्कथा मा स्वीकरोतु। एतत् सीरियल् अस्ति। अत्र सम्यक् अस्ति एतत् कथा महोदय, अहं पठितवान्। एतत् विक्रमार्ककथा बहु सम्यक्। बेतालकथा अत्यन्त समीचीनमस्ति, अहं पठितवान्। तत् वयं आम् आम्। इतोपि मम सूचना अस्ति। पदानि विषये अपि किञ्चित् व्याकरणं पठामः। का विभक्तिः भवति, कथं प्रयोगं कृतवन्तः, के कथं क्रियापदानि उपयोगं कृतवन्तः, केचन तत् विषये अपि किञ्चित् अवगाहना कुर्मः। व्याकरणस्वरूपे किञ्चित् अवगाहना कुर्मः, किञ्चित् चर्चां कुर्मः इति मम अभिप्रायः। आम् महोदय। यदा वयं परिच्छेदः पठामः, तदनन्तरं तत्र विशेषानि पदानि के उपयोगं कृतवन्तः, कानि पदानि उपयोगं कृतवन्तः, तदनन्तरं तस्य विशेषं किमस्ति इति पठति चेत् अपि किञ्चित् भविष्यति। कथं प्रयोगं कुर्मः, कदा प्रयोगं कुर्मः इति अवगाहना अपि भवति। तत्कारणेन बुद्धिः अवगाहना बुद्धिः भवति। अस्तु, तथैव कुर्मः। उत्तमसूचना महोदय। किन्तु अहम् एकमेव वदामि, कृपया वर्गस्य पूर्वमेव कथायाः पठनं कुर्वन्तु। किञ्चित् नूतनपदानां टिप्पणीम् अपि स्वीकुर्वन्तु। किञ्चित् नूतनपदानाम् उपयोगं कृत्वा वाक्यनिर्माणमपि कृत्वा तत्र आगच्छन्तु। तत्र आगत्य आलोचनां कुर्मः चेत् समयः तु किञ्चित् एव समयः न मिलति। अतः वर्गस्य पूर्वमेव कृपया कथायाः पठनं कृत्वा तत्र आगच्छन्तु इति अहं प्रार्थयामि। सर्वेषां प्रति अहम् एवमेव प्रार्थयामि। गृहे अपि एकवारं वा द्विवारं वा कथायाः पठनं कुर्वन्तु इति अहं वदामि। लिङ्क् सेम् एव खलु? लिङ्क् तथैव? अहं कथा पुनः प्रेषयिष्यामि महोदय। PDF एव प्रेषयिष्यामि, नो चेत् PDF तः कथां स्वीकृत्य प्रेषयिष्यामि। कोऽपि वक्तुम् इच्छन्ति चेत्, सुरेश बाबु महोदय किमपि वक्तुम् इच्छन्ति चेत् कृपया वदन्तु। अस्तु, अत्र श्रीधर महोदय, अब्जर्वर् श्रीधर इति अत्र अस्ति। महोदय वक्तुम् इच्छन्ति चेत् वदन्तु। अस्तु, नो चेत् समापनं कुर्मः वा? नमस्कारः महोदय, अहं लक्ष्मी वसुन्धरा अस्मि। नमस्कारः महोदय। नमस्कारः। अग्रिमवासरे अहं पठनं करिष्यामि महोदय, कथायाः। उत्तमम्। अत्र किं कर्तव्यं, ये पठितुम् इच्छन्ति ते कृपया अन्म्यूट् करोतु, नो चेत् हस्तम् उन्नयतु, हस्तं दर्शयन्तु। अधुना न, न एवमेव अहम् अग्रिमकक्षायामपि ये पठितुम् इच्छन्ति ते किं कर्तव्यं, हस्तं दर्शयन्तु, हस्तम् उन्नयतु, अहम् आह्वयामि, अवश्यम् आह्वयामि। नो चेत् अन्म्यूट् कृत्वा अत्र तिष्ठन्तु, अहम् आह्वयामि। वीडियो अन्म्यूट् करोति चेत् अग्रे आगच्छति। आम्, इति वीडियो अन्म्यूट् किमर्थम् आवश्यकं चेत्, यदि वीडियो ओपन् करोति तत्समये
भवतः नाम अग्रे आगच्छति, उपरि वीडियो आगच्छति। आगच्छति, सम्यक् द्रष्टुम् आवश्यकं भविष्यति। अस्तु अस्तु, उत्तमं, धन्यवादः महोदय। గురూజీ ఈ పీడిఎఫ్ ఒక్కటే పంపిస్తే బెటర్ లాగుంది, ఎందుకంటే అది చాలా ఎక్కువ జీబీ ఉంది గూగుల్ డ్రైవ్ లో. పంపిస్తానండి. లేదంటే నేను డౌన్లోడ్ చేశాను, నేను మీరు అనుమతిస్తే నేనైనా నెక్స్ట్ ఇది నేను పెడతాను. పీడిఎఫ్ మాత్రమే పెడితే తొందరగా డౌన్లోడ్ చేసుకోవచ్చు. గతసారి కూడా పీడిఎఫ్ మాత్రమే పంపించాను నేను. ఓకే ఓకే, లేకుండా పీడిఎఫ్ పంపించాను. ఇప్పుడు ఇంకా ఏమనుకుంటున్నారు? కాదు, లింక్ కన్నా కూడా ఈసారి ఏం చేస్తానంటే, మనం ఏదైతే విక్రమార్కుడు భేతాళ కథ ఏదైతే అనుకున్నామో ఆ కథ మాత్రమే కట్ చేసి అది మాత్రమే పంపిస్తాను ఈసారి నేను. ఇంకా చిన్నదిగా ఉంటుంది, అక్కడే చదువుకోవచ్చు అందరం కూడాను, అది హెవీ కాదు. అస్తు, ఏవం కుర్మః మహోదయ, చింతా నాస్తి. अस्तु महोदय, अवश्यं पाठम्। एकः सन्देहः महोदय, मारितवान् and कुटितवान् are different, no? Maritawaan is to killed, isn't it? आम् आम् आम्, ताडितवान् सम्यक् अस्ति, मारितवान् सम्यक् नास्ति। One same, isn't it? ताडितवान्, प्रहारितवान् सम्यक् अस्ति, ताडितवान् सम्यक् अस्ति। अत्र महोदय मारितवान् मरणम् इति, मरणपर्यन्तम् अत्र कुट्टति चेत् मारितवान् इति। किन्तु कुट्टनं तु अत्र मल्लयुद्धायां भवति खलु इति कुट्टनं। सः न मारति, मरणं तु न प्राप्नोति, एतत् कुट्टनं। प्रहारं तु किञ्चित् भिन्नं भवति। प्रहारं सः एव कथाकार रचयिता एव उपयोगं कृतवान्, प्रहारशब्दं सः एव उपयोगं कृतवान्। अत्र हरति प्रहारति अर्थात् ताडितवान्। प्रहरति इत्युक्ते हरति, पुनः पुनः करोति इति प्रहरति। प्रकृतवान्। अत्र नर्मदा महोदय इति अहं दृष्टवान्। नर्मदा महोदय अस्ति वा? महोदय, आम्, वदन्तु महोदय। अग्रे वासरे अहं पठामि। उत्तमम्, अत्युत्तमं महोदय, अवश्यं। हस्तं दर्शयन्तु, नो चेत् अन्म्यूट् करोतु। अस्तु महोदय, अहम् आह्वयामि। अस्तु, अन्यजनाः कृपया आगच्छन्तु, स्व अभिप्रायमपि प्रदर्शयन्तु। प्रभा महोदये, नमस्कारः। अस्तु, किमपि वदतु महोदय। त्रिवेदी महोदय, नमो नमः। नमो नमः। कथमस्ति अस्माकं कथा पठनम्? उपयोगाय वा? सम्यक् अस्ति। अहं PDF फाइलेन पठामि। पठन् शक्नोमि, संवादं न शक्नोमि। अस्तु, चिन्ता नास्ति महोदय, संवादं तु भवान् करोति इदानीं, किन्तु किञ्चित् करोति। अस्तु, आगामी रविवासरे भवान् अपि आगच्छन्तु। अहं तु कथां प्रेषयिष्यामि समूहे। एकवारं पठन्तु गृहे, एकवारं वा द्विवारं वा पठन्तु, किञ्चित् अवगमनमपि प्रयत्नं कुर्वन्तु। अधिकवारं पठन्ति चेत् अवगाहनम् आगच्छति। भाषा कठिनं नास्ति। अधिकवारं पठन्तु, 2, 3, 4, 5 अधिकवारं पठन्तु, अवगाहनम् आगच्छति। कथा खलु, बार बार पठतु। Sanskrit is not very difficult. If you read once or twice, you will get to know. That's what it's saying. 2, 3, 4 times you read it, you will get it automatically. बार बार देखो, 1000 बार देखो।
Even while reading the PDF file, I could understand what's going on in the story. सत्यं सत्यम् अस्तु यदि बहुवारं पठति चेत् सम्यक् भाषणमपि सम्यक् भवति, अवगाहनापि सम्यक् भवति, तथैव वक्तुं शक्नोति अपि। अस्तु महोदय, समापनं कुर्मः वा? भारतदेशे सार्धपञ्चवादनम् अभवत्। समापनं कुर्मः वा? अन्य कोऽपि वक्तुमिच्छन्ति चेत् कृपया वदन्तु, नो चेत् समापनं कुर्मः। अस्तु महोदय, गुरुजी अस्ति वा? नास्ति। अस्तु, एकवारम् अस्माकं महोदय, अग्रिमकक्षायां किं पठनं कुर्मः? चन्दमां कक्षा एव वा? समूहे अहं प्रेषयिष्यामि। अत्र विक्रम भेताल कथा इति प्रमुखकथा अस्ति खलु, अहं प्रेषयिष्यामि महोदय। अस्तु महोदय, धन्यवादः। प्रेषयिष्यामि, समूहे प्रेषयिष्यामि। एवमेव कृपया पठित्वा आगच्छन्तु। अस्तु अस्तु, धन्यवादः। समापनं कुर्मः। स्वस्ति श्लोकान् पठामि। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पौत्रिणः। अधनाः सधनाः सन्तु जीवन्तु शरदां शतम्। सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते। पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। धन्यवादः। इदानीं बाबू महोदयम् अहं प्रार्थयामि अस्माकं देश जातीयगीतं गायतु इति। कृपया सर्वे उत्तिष्ठन्तु इति प्रार्थयामि। जनगणमन इति गीतं सर्वे कृपया उत्तिष्ठन्तु। अस्तु महोदय, धन्यवादः। जनगणमन अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंध गुजरात मराठा द्राविड़ उत्कल वंगा। विंध्य हिमाचल यमुना गंगा उच्छल जलधि तरंगा। तव शुभ नामे जागे, तव सुभाषिष मागे। गाहे तव जय गाथा,
जनगण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे जय हिंद। जय हिंद। जय हिंद। स्वस्ति। धन्यवादः। महोदय महोदय शारदा महोदय make any many